नारायण देवेन्द्रवा भागा कुशलिना सन्ति श्रीचरणेषु प्रणम्यन्ते स्वामी पादाः नारायण प्रणाम स्वामी जी। नारायण नारायण नम्यन्ते स्वामी चरणं। नारायण जन्माद्यस्य यतः इत्यस्य सूत्रस्य मीमांसा चलति स्म। नम्यन्ते स्वामी जी। नारायण इदाग्रे पठ्यते संयुक्तमेतत् खरमक्षरं च व्यक्ताव्यक्तं हरदे विश्वमीशः विश्वाधिको रुद्रो महर्षि तस्मात् सर्वगतः शिवः मायिनं तु महेश्वरं तमीशानं वरदं देवमीड्यम् इत्यादि अनंतर संदर्भो यावदुपनिषत् समाप्तिः हरेश रुद्र शिव महेशान महेश्वर ईशानादि शिव साधारण नामभिरेव जगत् कारणस्य निर्देश दर्शनात् यह कारणानीति मंत्रस्य यह कारणानीति ये मंत्र वर्तते शीताश्वतर श्रुतिः शिवमेव जगत् कारणम् अपश्यन् नित्यम् अस्मिन्नर्थे तात्पर्यम् उन्नीयते। एवमेव संक्षेपेण उपबृंहितं कुरुं पुराणे समेत्यते महात्मानो मनयो ब्रह्मवादिनः वितेनिरे बहून् वादान् आत्मज्ञान संश्रयान्। कुर्म पुराणेऽपि श्वेताश्वतर श्रुतिरेव तावत् अनुदितम्। किं कारणं ब्रह्म कुतो स्म जाता जीवाम केम क्वच सन्निविष्टा इत्यादि श्रुतिरेव कुर्म पुराणे अस्यैव उपब्रह्मणं वर्तते। पुराणेतिहासाभ्यां किं वेदार्थम उपब्रह्मयेत वेदार्थम उपब्रह्मयेत इतिहास पुराणाभ्याम वेदार्थम उपब्रह्मयेत पास पुराणाभ्यां वेदम समुपबृंहेत वेदम समुपब्रह्मयेत एवं वेदम समुपब्रह्मयेत। तो तस्यैव संक्षेपेण उपबृंहितं पूर्वपुराणे समेत्यते महात्मानो मनयो ब्रह्मवादिनः वितेनिरे बहून् वादान् आत्मज्ञान संशयान्। किमस्य जगतो मूलम् आत्मा वा अस्माकमेव हि कोऽपि स्यात् सर्वभूतानां हेतुरीश्वर एव च इत्येवं मन्यमानानां ध्यानकर्मावलम्बिनाम् आविरासीन् महादेवी गौरी गिरिवरात्मजा। अत्र ये आविरासीन् महादेवी गौरी गिरिवरात्मजा इति कुतस्मात् प्राप्यते यतो हि मूलश्रुते ते ध्यानयोगानुगता न पश्यन् देवात्मशक्तिं स्वगुणैर्निगूढाम् इति वचोभिः या देवात्मशक्तिः स्वगुणैर्निगूढाम् ते मुनयः ब्रह्मवादिनः अपश्यन्। अत्र पुराणे पूर्वपुराणे आविरासीन् महादेवी गौरी गिरिवरात्मजा निरीक्षितास्ते परमेश पत्न्या तदन्तरे देवमशेष हेतुं पश्यन्ति शंभुं कविमीशितारं रुद्रं बृहन्तं पुरुषं पुराणम्। अत्र किमस्य जगतो मूलम् इत्यनेन कुतस्म जाता इत्येतद् अर्थो दर्शितः। आत्मा वा अस्माकम् एव हि इत्यनेन जीवामकेन इत्यादि सकलसंशयार्थः संगृहीतः। आत्मशब्दस्य दिष्टात्रिपरत्वात् कोऽपि स्यादित्यर्थेन कालस्वभावा नियतिर्यदृच्छा इति चिन्त्य
तत्र मूलश्वेताश्वतरश्रुतिः वर्तते। तत्र कालः स्वभाव इत्यादि मंत्रप्रतिपादित कालकारणत्वादिवाद निराससामर्थ्य सिद्धि सिद्ध सर्वकारणत्व सर्वेश्वरत्व विशिष्ट ब्रह्मरूप संशय धर्मी संप्रतिपत्ति उपन्यस्ताः शिवपुराणे अपि अंबिका महात्म्यं प्रस्तुत्य प्रपञ्चेन उपभूमितं मुमुक्षया पुरा केचित् मुनयो ब्रह्मवादिनः संशयाविष्टमनसो विमृशन्ति यथा तथम् किङ्कारणं कुतो स्म जाता कुतो जाता जीवामः केन वा वयं क्वचास्माकं सम्प्रतिष्ठा केन वाधिष्ठिता वयम् इह वर्तामहे शश्वतसुखेषु अन्येषु वा अनिशम्। तो अस्यैव उपब्रह्मणं शिवपुराणे अंबिका महात्म्ये दत्तम्। अस्य मन्त्रस्य द्वितीय अपरार्थस्य क्वचास्माकं प्रतिष्ठा केन वा वयम् इह वर्तामहि शाश्वतसुखेषु अन्येषु वा अनिशम् अविलङ्घ्या च विश्वस्य व्यवस्था केन वा कृता। नियतिः भवति अत्र नियतितत्त्वम् आगमिकानां यस्यपि नास्ति तथापि नियतिः यत् पूर्वमेव नियतम् विश्वस्य या अविलङ्घ्या व्यवस्था सा अत्र नियति इति पदेन कालस्वभावो नियतिरेदृच्छा नात्र युज्यते भूतानि योनिः पुरुषो योगो वैशां परेथवा अचेतनत्वात् कालादेः चेतनत्वेपि चात्मनः सुखदुःखादिभिः भूतत्वाद् अनीशत्वाद् विचार्यते। तत्रापि अनीशया शोचति मुह्यमानः जीवः यावत् स्वात्मा भेदेन अभ्युपगमः न भवति परमेश्वरस्य तावत् जीवः अनीशया शोचति मुह्यमानः। अनीशया आत्मनः ऐश्वर्यं विस्मार्य आत्मनः ऐश्वर्यं विस्मार्य मुह्यमानः शोचति। प्रणम्यन्ते स्वामिपादाः। नारायण अचेतनत्वात् कालादेः चेतनत्वेपि चात्मनः सत्रमो ध्वनिः सम्यक्तया प्राप्नोति सर्वेभ्यः श्रोतुं शक्यते किम्? जी आम्। तो सम्यक् आगच्छति पाण्डवाः। ते ध्यानयोगानुगताः प्रापश्यन् शक्तिम् ऐश्वरीं पाशविच्छेदिकां साक्षात् निगूढां स्वगुणैर्भृशं स्वगुणैर्निगूढाम् स्वगुणैः निज प्रभा निचुलितमणि प्रवेकवत् निज प्रभा प्रवेक निचुलितमणिवत् सा स्वगुणेभ्यः निगूढा शक्तिः एभ्यः अवलोकिता। एवं यथा तया विच्छिन्न पाशाः ते सर्वकारक शक्तिवन्तं महादेवम् उपश्यन् दिव्यचक्षुषा तु विमर्श शक्ति सबलिता पाशविच यावत् पाशवत्थः तावत् ते अज्ञातज्ञ पशुवत् स्थिताः अज्ञातज्ञकोटौ ते पर्यवसिताः। भगवत्या अत्र भगवती नाम अनुग्राहिकात्मिका शक्ति अनुग्राहिकात्मिकया शक्त्या उपकृताः ते छिन्नपाशाः सन्तः परमेश्वरं स्वात्माभेदेन अभ्युपगतवन्तः। एवं श्वेताश्वतरोपनिषद आम्नातस्य यदा तमो मंत्रस्य तदुपक्रम यदा तमः मन्ये ये आसीत् नासदीय सूक्तस्य तदुपक्रमस्य च तात्पर्यम् अस्माभिः शिवतत्त्ववीके शैवकरणामृते च प्रपञ्चेन उपपादितं तत्रैव अनुसन्धेयम्। ये प्रपञ्चे अस्य ग्रन्थकारः अपय्यदीक्षितः लिखति यत् अस्य विस्तरः मया येषु ग्रंथेषु शिवतत्त्वविवेके और शिवकरणामृते अस्माभिः लिखितं तत्रैव अनुसन्धेयम्। एतेन इदं निरस्तं
जगद कारणम वस्तु सदैव सौम्येदमग्रे आसीत् ब्रह्म वा इदमग्रे आसीत् आत्मा वा इदमेक एव अग्र आसीत् इत्यादि कारणवाक्येषु सद्ब्रह्मात्मशब्दैरुत्तरोत्तरं विशेषपर्यवसायिभिः सदरूपं ब्रह्म चैतन्यं च इत्येतावत्पर्यन्तं बुद्धिगृहीतम् एको ह वै नारायण आसीत् इत्यादिषु अनितरसाधारणेन नारायणशब्देन निर्देशात् छागपशुन्यायेन नारायण एव इति निश्चीयत इति सर्वेषां कारणवाक्यानां शिवे पर्यवसानं साक्षादेव प्रतिपादयति मन्त्रे अस्मदादीनामिव पूर्वं ऋषीणां सञ्जातं जगत्कारणं ब्रह्म किन्देवतात्मकम् इति संशयं प्रदर्श्य स्वयं निर्णेतुम् अशक्नुवन्तः ते ध्यानयोग प्रसादित परमेश्वरी कटाक्ष महिम्ना शिव एव इति निश्चयं लेभिरा इति प्रतिपादयति मन्त्रजाते। अनेनैव अस्य स्वात्माभेदेन स्वानुभवैकवेद्यत्वम् अस्य विषयस्य अपि भङ्ग्या सूच्यते। ग्रन्थजालानां ग्रन्थभरस्य परिशीलनम् अस्मिन्नेव अर्थे पर्यवसेयत्वेनैव फलितार्थः। यदि ग्रन्थजालः यदि ग्रन्थस्य तत्र तु ग्रन्थस्यपि येषां मतेपि आत्यन्तिकपरमनिश्चायकत्वं यावदेव ग्रन्थानां प्रयोजनं भवति। श्रुतिशिरसां परमनिश्चायकत्वं भवति इति अन्यत्र ये उक्तम् अनेन। एतेन इदं निरस्तं जगत्कारणं वस्तु सदैव सौम्येदमग्रे आसीत् तो तत्र आत्मा वा इदमे इत्यादि कारण सद्ब्रह्मात्मशब्दैरुत्तरोत्तरं विशेषपर्यवसायिभिः सदरूपं बृहच्चैतन्यं चेच्च इति एतावत्पर्यन्तबुद्धिगृहीतम्। अस्य यावद् अन्त्यप्रमाणावगतिः अन्त्यप्रमाणनिश्चयप्रमाणस्य तात्पर्यनिश्चयं यावत्तु बुद्धौ बौद्धः विषयः बुद्ध्या अधिगम्यते। तदनन्तरं स्वात्माभेदेन यदानीम् अभ्युपगमः भवति कथं भविष्यति भगवत्या कटाक्षात् स्वाविनाभावभूतया अनुग्राहिकात्मकया शक्त्या यदानीं पशुपाशाः विच्छिद्यन्ते तदानीं भवति स्वात्माभेदेन अभ्युपगमः। तदानीं भवति शिव एव इति निश्चयः। तो तत्तैः एव लिखितं ते ध्यानयोगानुगता न पश्यन्। यदि केवलं शास्त्र अध्ययनेनैव अभ्युपगमः स्यात् चेत् जगत्कारणं शास्त्राध्ययनेन भवति। नास्तिकानां मतम् एतत्। नास्तिकेभ्यः ये युक्तिः दीयते सर्वमाभाग एतद्दिनं भवता किमपि सूचितम् आसीत् स्वकीये प्रवचने। यदि शास्त्राणां सृष्टौ अन्तर्भावः यत् सृष्टं तत् सृष्टिमूलं सृष्टिकारणं सृष्टिकारणविषये प्रमाणीकर्तुं न शक्यते। स्वयं सृष्टत्वात् सृष्टिमूलत्वात् सृष्टौ अन्तर्भावात् प्रमाणानां वेदादिशास्त्राणां सृष्टि कारणविषये एतेषां प्रामाण्यं न सिद्ध्यति। नास्तिकानां तत्र यावत् अस्य अन्त्यप्रामाण्यं स्वयं निर्णेतुम् अशक्नुवन्तः ऋषयः ध्यानयोग परमेश्वरी कटाक्षमहिम्ना शिव एवेति निश्चयं लेभिरा। शिव एव जगत्कारणम् इति निश्चयं लेभिरा इति प्रतिपादयति मंत्रजाति च जागृति क्षुद्रबुद्धि कल्पित न्याय संचारेण अन्यत्र पर्यवसाना संभवात्। ये एकः वर्तते कस्य भर्तृहरिणा एकमति प्रज्ञा विवेकं लभते भिन्नैरागमदर्शनैः कियद्वा शक्यमुन्नेतुं स्वतर्कम् अनुधावता तद उत्प्रेक्षमाणानां पुराणैरागमैर्विना अनुपासित वृद्धानां विद्यानाति प्रसिद्धति।
प्रज्ञाविवेकादिभिः निर्णेतुम् अशक्नुवन्तः ते ध्यानयोगप्रसादितो परमेश्वरी कटाक्षं महिमना शिव एव इति निश्चयं लेविर इति प्रतिपादयति मन्त्रजाते। यदा तमो मन्त्रादिगत शिवादिशब्दानां वृत्त्यन्तरेण शिवान्वयपरत्वे तदविरोधेन सर्वेषां कारणवाक्यानां च पर्यवसानं सम्भवति इति चेत् न यदा तमो मन्त्रगतः यदा तमः इति नासदीयसूक्ते यद्यपि शिव इति पदं नास्ति तथापि शिवादिशब्दानां वृत्त्यन्तरेण शिवान्यपरत्वं भवति। तेन विरोधे सति कारणवाक्यानां तत्र पर्यवसानं सम्भवति। शिवव्यतिरिक्ते कस्मिंश्चित् अन्यस्मिन् वस्तुनि परमकारणत्वं सम्भवति इति चेत् न यदा तमो मन्त्रगतस्य शिवशब्दस्य नारायणवृत्तित्वे मन्त्रवाक्ये वैयर्थ्यापत्तेरुक्तत्वात् क्षरं प्रधानम् अमृताक्षरं हरः इत्यादि मंत्रेषु श्रुतानां हरादिशब्दानामपि जगत्कारणधर्मित्व धार्मिक स्ववाच्य तदितर देवता विशेष कोटि संशय प्रदर्शनानन्तरं निर्णयवाक्ये श्रुतानाम् अयं स्थाणुः पुरुषो वा इति संशयानन्तरम् अयं पुरुष एव इति निर्णयवाक्ये श्रुतस्य पुरुषशब्दस्येव व्यवच्छेदनीयायां प्रतिकोटौ वृत्त्ययोगात्। जी बॉबी जी स्पष्टं भवति न वा? जी स्वामी जी। न च क्वचित् किंचित् कारणवाक्ये नारायणशब्दस्य अभ्यासदर्शनेन अवगमात् तस्यापि वृत्त्यन्तरं न युज्यत इति वाच्यम्। नारायणशब्दस्य अभ्यासदर्शनेन क्वचित् कारणवाक्ये क्वचित् कारणवाक्ये नारायणशब्दस्य अभ्यासदर्शनेन अत्र नारायणशब्दस्य क्वचित् कदाचित् अभ्यासः पुरुषस्य तु वर्तते। ततो विराड जायत विराजो अधिपूरुखः सजात्युत्तरिचत पश्चात् भूमिधोपरः इत्यादि वचोभिः पुरुष इत्यस्य अभ्यासः दृश्यते। पुरुष इति पदस्य अभ्यासः दृश्यते। कारणे बहुषु अभ्यस्तथा तस्य विषय प्राण आकाश शब्दवत् वृत्त्यन्तरकल्पन सहिष्णुत्वेन अन्यथा सिद्धत्वात् यत्र अपरः वृत्त्यन्तरं न युज्यत इति न वाच्यं। कारणे बहुषु अभ्यासस्तस्यापि तस्य तद्विषयक प्राणाकाश शब्दवृत्त्यन्तरकल्पन सहिष्णुत्वेन सहिष्णुत्वेन अन्यथा सिद्धत्वात् तत्र वृत्त्यन्तरम् अपि युज्यते इति अस्य संक्षेपः। किं च वेदार्थो यः स्वयं जातः तत्राज्ञानं भवेदपि ऋषिभिर्निश्चिते तस्मिन् का शंका स्यात् महात्मनः। यः स्वयं जातः वेदार्थः तस्मिन् अज्ञानं भवेदपि तत्र अज्ञानं को भवति अनाप्तत्वात्। अनाप्तत्वं भ्रम विप्रलिप्सा करणापाठवादिभिः यदि वेदार्थः एभ्यः संकुचित धीमदां यदि वेदार्थः कल्प्यते संकुचित धीमद्भिः यदि वेदार्थः कल्प्यते तत्र परम अज्ञानं स्यात्। अज्ञानं भवेदपि किन्तु ऋषिभिर्निश्चिते तस्मिन् का शंका स्यात् महात्मनः। यदि निश्चय ऋषिभिः ऋषयः भवन्ति मन्त्रदृष्टाः तस्य मन्त्रस्य कोऽभिप्रायः इति ऋषिभिरेव सम्यक् अधिगन्तुं शक्यते। मंत्रार्थकल्पनायां तु व्यत्ययो बहुलं छन्दसि तत्र एभ्यः एव सर्वेभ्यः स्वमनः अनुकूलं वेदार्थः कल्प्यते किन्तु तत्र अज्ञानं वरं स्यात्। किन्तु ऋषिभिः यस्य मन्त्रस्य यो अर्थः यद्वा यस्य पदस्य यो अर्थः अधिगतं दृष्टारः भवन्ति दृष्टं यो अर्थः दृष्टः स एव दृष्टः वेदार्थो अभ्युपगन्तव्यः।
तत्र श्वेताश्वतरोपनिषद क्रमार्थ निर्णायकानि वचनानि प्राग उदाहृतानि तदनन्तरस्यापि संयुक्तम् एतदक्षरम् अक्षरं च इत्यादिः उपनिषत् समाप्ति पर्यन्तस्य तत्संदर्भस्य अर्थनिर्णायकः शिवपुराणे पशुपाशपतिनिर्णयाध्याये दृश्यते। इस शिवपुराणे पशुपाशपतिनिर्णयाध्यायः क्व वर्तते? शिवमुनि जी भवता शिवपुराणस्य कथा कृता कदाचित्? समाप्ति पर्यन्तं तु नादिकं सामुखेन पश्यामः भीतुं शक्नुमः प्राप्तिः। ध्वनि आयाति न? हाँ, इदानीम् आयाति। पशुः पाशः पशुपाशपतिः निर्णयाध्याये दृश्यते। एवं च यद्यपि विष्णुपुराणादिषु श्रुतसृष्टिवाक्येषु कारणस्य नारायणनामभिरपि निर्देशो दृश्यते, तथापि शब्दतो अर्थतः क्रमतश्च तत्तदुपनिषदसन्दर्भस्पर्शीनि उपबृंहणानि प्रबलानीति तैरैव तदर्थ निर्णयो युक्तः। न च उपबृंहणानुसारेण शिवविषयकारणवाक्यानां तद्विरोधिकारणवाक्यान्तरेभ्यः प्राबल्यम् उपबृंहणीयशब्दार्थक्रमस्य अस्पर्शित्वेन तद्विरुद्धपुराणान्तरादिभ्यः प्राबल्यं प्राबल्यसिद्धौ परस्पर अनपेक्षणात् अन्योन्याश्रयः शङ्कनीयः। वनसिंहन्यायेन प्राबल्यसिद्धौ अरे वनसिंहन्यायः भवति। सिंहः स्ववने प्रबलतरः भवति। जी। यदि क्वचित् नगरादौ प्रविष्टः मार्यते, यद्वा स्ववने सिंहः बलवान् भवति अन्यत्र नहीं। वनसिंहन्यायेन प्राबल्यसिद्धौ परस्परापेक्षणस्य अदोषात्। यद्वा वने सिंहः वने एव सिंहः भवति, एवं परस्पर अपेक्षणाद् अन्योन्याश्रयदोषः अत्र न भवति। एतेन इयमविशङ्का निरस्ता। शिवविषयकारणवाक्यानां सर्वज्ञत्वादि षाड्गुण्य अष्टाविधान प्रवृत्ति निमित्त रूप न्याय उपस्कृततया यत्प्राबल्यं मुक्तं तन्न संगच्छति। ज्ञानमप्रतिपन्नस्य वैराग्यं च जगत्पति ऐश्वर्यं चैव धर्मस्य सहसिद्धं चतुष्टयम् इति हिरण्यगर्भे ज्ञानशक्तिपरैश्वर्य वीरतेजांसि अशेषतः भगवत्शब्दवाच्यानि विना हयैर्गुणैरिति। नारायणे च कारणत्वोपपादक संज्ञा सार्वज्ञादेः पुराणेषु प्रतिपादनोपलम्भाद् हिरण्यगर्भादीनामपि जगज्जन्मादिकारणत्वात् तदाक्षेपक धर्म प्रवृत्तिनिमित्तक नाम सद्भावाच्च। हिरण्यगर्भस्य हि सृष्टा विधाता सृडविधिः वेदाविरिञ्चि इति नाम्नां जगन्निर्मातृत्वं प्रवृत्तिनिमित्तम्। आत्मभूः स्वयंभूः इति नाम्नो जगन्मूलकारणत्वोपपादकं स्वयं जनिराहित्यं विश्वात्मनात्मनो जगदुपादानत्वोपपादकं सार्वात्म्यं लोकेश प्रजापति नाम्नोः स्थितिहेतुत्वोपपादकं सर्वैश्वर्ये द्रुहि दक्षिभ्याम् अनिच इति द्रुह्यति इति अनिच इति द्रुह्यति। इनचन्तस्य द्रुहिणनाम्नः सर्वसंहर्त्री परमेष्टि नाम्नः परमपदावस्थायित्वं शम्भुनाम्नः। तो अत्र एवम् आत्मभू स्वयंभू इत्यादि नाम्नां तत्र जगन्निर्मातृत्वादि प्रवृत्ति निमित्तं तत्र नामसु भेदः वर्तते। मेरा स्लाइड सन्नीता क्यों निर्गता हुआ? इदानीं सन्नीता गुरुवार इदानीं क्वचित्
आगत आगत त्यानंतर सांगतात नारायण ओम नमो नारायण सांगतात नारायण नारायण ब्रह्मनाम्नो निर्दशे बृंहत्वं प्रवृत्तिनि विष्णुर्विवासुदेवनाम्नो वसत्यस्मिन् सर्वम् इति वस्यति छिनत्ति सर्वम् इति वासयति छादयति सर्वजीवान् इत्यर्थे वसनिवासी वसुच्छेदने वस आच्छादन इति धातुभ्यो बहुलग्रहणात् जो उण् प्रत्यये सति निष्पन्नस्य वसुशब्दस्य देवशब्दस्य च समानाधिकरणसमासपदरूपस्य सर्वभूतस्थितिसंहति विरोधानकर्तृत्वं प्रवृत्तिनिमित्तं विष्णुनाम्नः सर्वत्र व्याप्तत्वं स्वयंभूनाम्नो स्वभूनाम्नो जनिराहित्यं मच्युतनाम्नः क्षरणराहित्यं प्रवृत्तिनिमित्तादि इत्यादि दृश्यते। तस्मात् पुराणप्रतिपन्न एकः भागवते श्लोकः आयाति शब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः। जी अपार्थै नामभिः यद्धि ध्यायति तत् केवलं शाब्दिकानां शाब्दस्य पन्था। ये सम्यक् स्मर्यते शिवम जी। तस्मात् की आवश्यकता व्यवसाय बुद्धिः परिश्रमं तत्र समीक्षमाणः ये अन्विष्यतां क्वचित् प्राप्नुयात् चेत्। परिश्रमं तत्र द्वितीये परिश्रमं तत्र समीक्षमाणः वासुदेवशब्दस्य देवशब्दस्य च समानाधिकरणसमासरूपस्य सर्वभूतस्थिति संहृतितिरोधानकर्तृत्वं प्रवृत्तिनिमित्तं विष्णुनाम्नः सर्वत्र व्याप्तत्वं स्वयंभूनाम्नो जनिराहित्यमच्युतनाम्ना शब्दस्य हि ब्रह्मण एष पन्था यत्नामभिर्ध्यायति धीरपार्थैः परिभ्रमं तत्र न विद्यते ताहि मायामये वासनायाश्रयानः। अतः कविर्नामसु यावदर्थः शागप्रमत्तो व्यवसाय अतः यथार्थे नयते इति तत्र समीक्षमाणः। अतः कविः नामभिर्यावदर्थः अच्छा तो अत्र नामसु यावदर्थः अर्थानुसन्धानपूर्वकम् एव जनैः नाम्नाम् उच्चारणं तत्र भवति। तज्जपस्तदर्थभावनम् अर्थभावनम् एव तत्र प्रमुखं भवति। अर्थभावनायाः सति तत्र विष्णोः वासुदेव इत्यादीनां कश्चित् व्यक्तिविशेषनिर्देशः न भवति। वासयति छादयति वसुनिवासे वसुच्छेदने वस आच्छादने इत्यादि धातुभ्यः बहुलग्रहणात् उण् प्रत्यये सति निष्पन्नस्य वासुदेव वासुशब्दस्य देवस्य च समानाधिकरण समास पदरूपस्य सर्वभूतस्थितिसंहृतितिरोधानकर्तृत्वं प्रवृत्तिनिमित्तं विष्णुनाम्नः सर्वत्र व्याप्तत्वं स्वयंभूनाम्नो जनिराहित्यमच्युतनाम्नः क्षरणरहितम् अच्युतं तत्र च्यवनं क्षरणम् एव तावत् प्रवृत्तिनिमित्तमित्यादि दृश्यते। अस्मात् पुराणप्रतिपन्नं सर्वज्ञादिकं पुराणप्रतिपन्नं सर्वज्ञादिनाम्नां निमित्ततया लब्धम् इन्द्रियाणाम् इन्द्रियनाम प्रवृत्तिनिमित्तितुल्यं लिङ्गजातं न च शम्भोः परभावनिर्णायकत्वेन। ये अग्रे पठितुं शक्यते। जी स्वामी लिंगजातं च न शम्भोः परभावनिर्णायकत्वे सृज्यन् मम ध्वनि आयाति सामने आमां परभावनिर्णायकत्वे सृज्यनुग्राहकम् इति अभिव्रीयोपब्रह्मणीयोरिव आनतर्कयोर परस्परं अनुग्राह्यनुग्राहकभावेन च
वनसिंहन्यायविषयतया वनानुप्रविष्टसिंहस्य तद तथा अननुप्रविष्टसिंहादिव स्वतः प्रबलं मंत्रोपनिषन्मन्त्रजातं प्रमाणं प्रविष्टः ऋतस्य सार्वज्ञादेः तद अननुप्रविष्टात् देवतान्तरे श्रुतात् सर्वज्ञादितः प्रबलत्वेन तत्साम्यापात साम्यापादाने शिव विष्णुआदि नारायणादि वचोभिः वासुदेवादिभिः योऽर्थः निष्पद्यते सैव तदेव शिव शब्द वाच्यम आनंदादि धर्माश्रयतया सिद्धम। ये मूले श्रीकंठ भाष्ये लिखितम्। अतः आनंदादीनां विकल्पादि चिंता निरर्थिका। मायां तु प्रकृतिं विद्यात् इति मायायाः प्रकृतिः ईश्वरात्मिका एव मायिनं तु महेश्वरम् इति वाक्यशेषात्। मायां तु प्रकृतिं विद्धि मायिनं तु महेश्वरम् इति वाक्यशेषात् सूक्ष्म चिदचिद विशिष्टं ब्रह्म कारणं स्थूल चिदचिद विशिष्टं ब्रह्म कार्यं भवति। ये अस्माकं भाष्ये विलिखितम्। एकः जनः मम पार्श्वे आगतः। तत्र कश्चित् विवादः प्रसक्तः यत् भगवता भाष्यकारेण जगत्कर्ता ईश्वरः नास्ति इति प्रतिपादितं ब्रह्मसूत्रभाष्ये। यद्वा जगत्कर्ता ईश्वरः वर्तते इति न क्वापि उल्लिखितम्। तत्र कश्चित् तत्रत्य एव छात्रः तस्य भाष्यांशम् आनीतवान्। अस्माकं शाङ्करभाष्ये तु विशिष्टस्य जगतः विशिष्टस्य ब्रह्मणः कर्तृत्वं भवति इति प्रतिपादितम्। किन्तु अस्मिन् भाष्ये श्रीकण्ठभाष्ये सूक्ष्म चिदचिद विशिष्टं ब्रह्म कारणं स्थूल चिदचिद विशिष्टं ब्रह्म कार्यं भवति। अर्थात् स्थूल चिदचिद विशिष्टस्य कार्यस्य जगतः सूक्ष्म चिदचिद विशिष्टं ब्रह्म कारणं भवति। अर्थात् ईश्वरः चिदचिद विशिष्ट जगज्जन्मादि हेतु सदादि विशिष्टः ब्रह्म ईश्वर एव भवति। तदेव ईश्वरस्य जगत्कर्तृत्वं आद्यशंकराचार्येण भगवता भाष्यकारेण न निराकृतं। किं हाँ जी साधितमेव। अत्र सूक्ष्मचिदचिदविशिष्ट स्थूलचिदचिदविशिष्टयोः हेतुः अस्य ये पुरा पूर्वमेव स्यात् चिदचिद विशिष्टं यदि केवलं चिन्मात्रस्य स्यात् चेत् तो तत्र अतिव्याप्तिः भवति अचित्सु। यतो हि सृष्टि चिदचिद रूपा। यदि केवलम् अचिद रूपा तो तत्र पुराणादिषु क्वापि उल्लेखः नास्ति, तत्र शास्त्रेषु उल्लेखः नास्ति। तो तत्र केवलं चिन्मात्रस्य एव कार्यकारणभावः स्यात् चेत् तच्च विसङ्गतम्। यदि केवलं अचित् मात्रस्य एव कार्यकारणभावः स्यात् तर्हि अपि तत्सम्मतं नास्ति। अत एव चिदचिद विशिष्टस्य ब्रह्मणः चिदचिद विशिष्टस्य कार्यस्य जगतः कारणत्वं भवति। अस्मिन्नेव पूर्वमस्य समाधानं जातम्। न च शिवस्य सार्वज्ञादिकं पुराणमात्र प्रसिद्धम्। शिव इत्यादीनां सार्वज्ञत्वं ये केवलं पुराणे लिखितम्। यः कालकालो गुणी सर्वविद्यः तदादिमध्यान्तविहीनमेकं पठ्यताम्। चिदानन्दरूपमद्भुतं इत्यादि सिद्धिषु शिष्य शिवस्य सर्वाद्वयादि सत्त्वा न च इन्द्रशब्द इति परमैश्वर्य इति धातोः निष्पन्नः येन तत्साम्यं भवादिनाम्ना आपद्येत। इंद्र शब्दः इति धातोः न निष्पन्नः इति ब्रवीति अप्पय्य दीक्षितः। इति धातुः इति परमैश्वर्यं येन तत्साम्यं भवादिनाम्नाम् आपद्येत। तत्र इन्द्रादिषु अपि अनुरूपम् ऐश्वर्यं भवति। येषामपि जगत्कारणत्वं कथं न भवति, यतो हि इति परमेश्वर्यं। किन्तु अत्र केवलम् एकान्ततः
परमेश्वरस्य साम्ब परमेश्वरस्य एव जगत्कारणत्वं यद्वा परमेश्वरस्य एव परमकारणत्वं साधयितुं तत्सर्वं निरसु वेदेषु तु इन्द्र एव भवति एतद्दिनम् अस्माभिः अधीतं ये ब्रह्मयज्ञे मण्डलब्राह्मणोपनिषद् इत्यस्मिन् ये सन्ति किं ये निर्गतः किं नाम देवेन्द्रमिश्रमहाभागः निर्गतः इति प्रतीयते देवेंद्र मिश्र ये तत् श्रावणी उपागर में ब्रह्मयज्ञ विधानं पठ्यते तत्र इंद्र इति पदम् इति पारमेश्वर्ये पद एव अर्थे स्वीक्रियते किन्तु अत्र भवादिनाम्नाम् आपद्येत येन तत्साम्यं भवादिनाम्नां साम्यत्वम् इंद्र इत्यादि नाम्नां न भवति नाम प्रवृत्तिनिमित्तितः पठ्यताम् नाम प्रवृत्ति निमित्तितः परभाव शुद्धौ ईश्वरमधिस्वर नाम शिवादि इंद्र महेंद्र नाम चक्रोधिकः स्यात् वा आप वज्रेन्द्राब्रवज्रे इत्यादि सूत्रेण इंद्र शब्दः इंद्री तीक्ता तीक्तम् इति धातु विद्यते ब्रह्म तेजोभिः इत्यत्र पूर्वान् वृत्त अनप्रत्ययान्तु निपातः न तो इति परमेश्वर्य इति धातु इंद्र इंद्र इति इत्यत्र ततो ततो रन प्रत्यय विधाने नैव ये पुरा बोलता विच्छेदः सम्यक् न कृतम् इंद्राय ऋज्रेन्द्राय वज्रे इत्यादि सूत्रेण हि इंद्र शब्दः ये इंधी दीप्तौ इति धातोः युज्यते ब्रह्मतेजोभिः इत्यर्थे तत्पूर्वानुवृत्त रन प्रत्ययान्तो निपातितः न तो इति परमेश्वर्य इति धातोः इन्दति इत्यर्थे यदि रन् इत्यस्य यः निपातः तत्र रन् प्रत्ययान्तः पूर्वानुवृत्त रन् प्रत्ययान्तः निपातितः और परमेश्वर न तु इति परमेश्वर्य इति धातोः इन्दति इत्यर्थे रन् प्रत्यय विधानेन रूपसिद्धि संभवे निपातन प्रयोजनाभावात् स्पष्टं जातम् पुराणेन प्रोक्तम् इति परमेश्वर्यम् इति धातोः इंद्र शब्दः न निष्पन्नः तत्र कथं न निष्पन्नः ऋज्रेन्द्राग्रवज्रे इत्यादि सूत्रेण इंद्र शब्दः ये इंधी दीप्तौ धातोः इष्यते इध्यते ब्रह्मतेजोभिर् इत्यर्थे तत्र रन् प्रत्ययान्तः निपातितः किन्तु इति परमेश्वरी इति धातोः इन्दति इत्यर्थे रन् प्रत्ययस्य विधाने तत्र रूपसिद्धि यद्यपि भवति तथापि तत्र रूपसिद्धि निपातन प्रयोजनाभावात् तत्र रन् प्रत्ययस्य निपातनं न भवति अत एव एतत् सूत्रवृत्तौ इन्दति धातोः इंद्र शब्द निपातनम् उक्त्वा वृद्धि वपिभ्यां रन् वृद्धि वपिभ्याम रन् इति पूर्वसूत्रे इन्दति धातोरपि ग्रहणेन रूपसिद्धि संभवे निपातन प्रयोजनं नास्ति इति अस्वारस्यादि इध्यते तेजोभिः इदीन्द्र इति इंधि धातोः निपातनम् आश्रितम् एवं ब्रह्म हि देवेभ्यो विजिज्ञा पठ्यताम् एवं ब्रह्म ही देवेभ्यो विजिज्ञा इति तलवकारिणां उपनिषदि उक्तेन प्रकारेण असुर विजय समये ब्रह्म एजयति यमानः आसुरस्य वृत्रस्य वधे इतरां तैरिको जात इति महेन्द्र इत्युच्यते अतएव श्रूयते महान् वा अयमभूत् यो महान् वा अयमभूत् यो वृत्रमवधीत इत्तन्महेन्द्रस्य महेन्द्रत्वम् क्वचित् ब्राह्मणग्रन्थे वर्तते तस्मात् उक्तिन्यायान्
फलाच्छिव एव तु कारण चेतः अवधारणादिबलात् सदानुसत्यानानां वेदानाशाद्य येषां विकल्पेन समुच्चयेन वा कारणत्वं कृत्पन्नमित्यक्षन्ति तदपि एवं निश्यते आवकाशः तदेव यत् सर्वज्ञत्व नियन्तृत्वाद्या श्रेयतया तदेव सामान्य तत्त्वसामान्यतो विशेषतश्च ज्ञानानन्दादि धर्माश्रयत्व सिद्धेः कारणवाक्यस्य अवधारणा न शाखान्तर्गत कारणवाक्यस्यन्तरूपान्तरव्यावर्तनात् किन्तु आनन्दाध्येव इति अवधारणा मूला स्थूलानन्दति न्यायेन ये आनन्दाध्येव ये वर्तते आनन्दाध्येव खलु वान् भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन् अभिसंविशन्ते। वि अवधारणं स्थूलारन्धति न्यायेन ब्रह्मणि क्रमेण पूर्वप्रतिपादिता अन्नादिविज्ञानान्तराणां व्यावर्तकं सदैव इत्यवधारणम् इदानीं पृथिव्यादिषु दृश्यमानस्य स्थूलरूपस्य सर्गाद्यसमये व्यावर्तकं प्रज्ञानघन वाक्यं तु अत्युज्ज्वलस्य रत्नस्य अन्तर्बहिश्च प्रभया इव ब्रह्मणः प्रज्ञानगुणेन व्याप्तिप्रतिपादकं न कस्यापि ब्रह्मणि व्यावर्तकम्। ये स्थूलारुन्धति न्यायः ये कस्मिंश्चित् ये प्रायशः इदानीं दक्षिणभारते वर्तते अत्र अरुन्धती दर्शनं विवाहपद्धत्याम् उत्तरभारते अपि वर्तते किम् दिवाकर्जी उत्तरभारते मन्ये नास्ति प्रथा तत्र अरुन्धती दर्शनं भवति विवाह संस्काराङ्गत्वेन उपयमनं तत्र अरुन्धती तत्र अन्यान् तारान् प्रदर्श्य तेषु स्थूलारुन्धति अत्र पुरा एकः न्यायः आगतः प्रकाशवान् चन्द्रः तद्वत् स्थूलतमा तारा अरुन्धति इति ज्ञाप्यते। तो एवं अन्नमयादीन् उद्दिश्य अन्यमयादीन् निर्दिश्य अन्नमयादिभ्यः परतरः आत्मा भवति ब्रह्म वा भवति इत्यस्य नाम स्थूलारुन्धति न्यायः। जी व्यावर्त हाँ अतो नावधारणात् अविरोधो अपीति भाव मायैपोपादानम् इति शङ्कां दर्शति मायया सत्यं मायोपादानम् इति ब्रह्माभिपादानमेव कार्यावस्थाश्रयत्वं मायया उपादानं तत्सिद्धकार्यावस्थाश्रयत्वरूपं हि मायाया समर्थ्यमानः मायाया इति सत्यं मायां तु प्रकृतिं विद्धि मायायाः मायिनं तु महेश्वरं मायायाः उपादानत्वम् अस्य ये वर्तते ब्रह्मसूत्रे पत्युरसामञ्जस्यात् तत्र केचित्सु पाशुपतादिदर्शनेषु मायाया उपादानत्वं भवति क्वचित् पशुपतेरेव पत्युरेव उपादानत्वं भवति मायाया न भवति क्वचित् मायोपेतस्य परमेश्वरस्य उपादानत्वं भवति। तो एवं अत्र उभय एव पक्षः अपृथक् सिद्धकार्यावस्था आश्रयत्वरूपं हि मायाया उपादानत्वं समर्थनीयं। यत्र कार्यावस्था आश्रयत्वं पृथक् न भवति तत्र मायायाः उपादानत्वं तत्र समर्थ्यमानम् एव ब्रह्मपर्यन्तम् आयाति। नित्ययोगे खलु मायिनाम् इति मायी शब्दात् इनि प्रत्ययः ततश्च मायायाः ब्रह्मप्रत्यक्षैव मायाः
कार्यावस्थाया अपि पृथक् एवञ्च यद्यपि ब्रह्माश्रया माया यदाद्यचेतनरूपेण परिणमति ब्रह्माश्रया तदाश्रय दीवाश्रया च चिच्छक्ति ज्ञानादिरूपे न तु ब्रह्मा केनापि केनाप् केनाप्याकारे तथापि तथा प्रगमनानां परिणाममानानां मायादीनां ब्रह्मैवायुतसिद्धौ आश्रयत्वपरिवशान् ब्रह्मपर्यन्तम् उपादान माया माया मायातीप्तिका ननु यद्येवं कार्यावस्था से रूप अनुपादानत्वं इष्यते तदा यथा मृदु भावी घटावस्थाश्रयतायाः पिण्डावस्था विशिष्टत्वेन कारणस्य घटावस्था कार्यत्वम् एवं ब्रह्मणः सर्गाद्यसमये सूक्ष्मचेतनाचेतनत्वेन कारणत्वे स्थूलचेतनाचेतनविशिष्टत्वेन कार्यत्वम् अपि स्यात् इत्याख्यास्ति परिहरति सूत्रैः एवं व्यक्ति विशेष व्यवस्थित ब्रह्मत्व निर्धारण प्रयोजन पर्यवसित्वात् जगज्जन्मादि ब्रह्म लक्षणं त्रुटि एतद् उपपन्नम् इत्यदि करणार्थं संहरति अत इति एवं तटस्थ लक्षणस्य व्यवस्थितौ तदुपलक्षितस्य गुणविद्यः विशेषरूपं स्वरूपलक्षणम् अपि व्यवतिष्ठत इति इति भावः एवं तटस्थलक्षणव्यवस्थितौ तटस्थलक्षणं जन्माद्यधिकरणे जी तदनन्तरं गुणविग्रहविशेषरूपं स्वरूपलक्षणम् अपि व्यवतिष्ठत स्वरूपलक्षणम् अग्रे वक्ष्यमाण शास्त्रनिर्णित्वाधिकरणे स्वरूपलक्षणं मीमांस्यते सूत्रपदच्छेदः जन्मादि अस्य यतः ये अस्माकं पक्षः वर्तते अच्छा किञ्चित् भोविजी जी स्वामी चरण पठ्यतां किञ्चित् प्रपञ्चसारः इत्यस्मात् अग्रे पठ्यतां पूरयिष्यामि ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने पुरम्यन्ते स्वामिपादाः परमति ओम नमो नारायण संतदा किञ्चित् नारायण नारायण ये पंच ये प्रपंचसारः चलो श्वः श्वः अभ्येष्यामः नारायण जी सर ग्रुप पे लगा था